श्रीपितृस्तोत्रम् ब्रह्मोवाच नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्टिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदा पराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्तान्तपोहोम जपादीन्यस्य दर्शनं महागुरुश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् इदं स्तोत्रं पितरः पुण्यं यः पठेत् प्रियतो नरः प्रत्यहं प्रातरुत्थाय पितृसरादिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञत्वादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्राविधायैव प्रायश्चित्तं सुखी भवेत्। पितृप्रीतिकरैर्नित्यं सर्वकर्माण्यथार्हिति नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्टिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदा पराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्तान्तपोहोम जपादीन्यस्य दर्शनं महागुरुश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् इदं स्तोत्रं पितरः पुण्यं यः पठेत् प्रियतो नरः प्रत्यहं प्रातरुत्थाय पितृसरादिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञत्वादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्राविधायैव प्रायश्चित्तं सुखी भवेत्। पितृप्रीतिकरैर्नित्यं सर्वकर्माण्यथार्हिति नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्टिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदा पराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्तान्तपोहोम जपादीन्यस्य दर्शनं महागुरुश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् इदं स्तोत्रं पितरः पुण्यं यः पठेत् प्रियतो नरः प्रत्यहं प्रातरुत्थाय पितृसरादिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञत्वादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्राविधायैव प्रायश्चित्तं सुखी भवेत्। पितृप्रीतिकरैर्नित्यं सर्वकर्माण्यथार्हिति नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्टिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदा पराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्तान्तपोहोम
जपादीन्यस्य दर्शनं महागुरुश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् इदं स्तोत्रं पितरः पुण्यं यः पठेत् प्रियतो नरः प्रत्यहं प्रातरुत्थाय पितृसरादिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञत्वादिवाञ्छितं नानापकर्म कृत्वापि यः स्तोति पितरं सुतः स ध्रुवं प्राविधायैव प्रायश्चित्तं सुखी भवेत् पितृप्रीतिकरैर्नित्यं सर्वकर्माण्यथार्हिति नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्टिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदा पराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्तान्तपोहोम जपादीन्यस्य दर्शनं महागुरुश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् इदं स्तोत्रं पितरः पुण्यं यः पठेत् प्रियतो नरः प्रत्यहं प्रातरुत्थाय पितृसरादिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञत्वादिवाञ्छितं नानापकर्म कृत्वापि यः स्तोति पितरं सुतः स ध्रुवं प्राविधायैव प्रायश्चित्तं सुखी भवेत् पितृप्रीतिकरैर्नित्यं सर्वकर्माण्यथार्हिति नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्टिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदा पराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्तान्तपोहोम जपादीन्यस्य दर्शनं महागुरुश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् इदं स्तोत्रं पितरः पुण्यं यः पठेत् प्रियतो नरः प्रत्यहं प्रातरुत्थाय पितृसरादिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञत्वादिवाञ्छितं नानापकर्म कृत्वापि यः स्तोति पितरं सुतः स ध्रुवं प्राविधायैव प्रायश्चित्तं सुखी भवेत् पितृप्रीतिकरैर्नित्यं सर्वकर्माण्यथार्हिति नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्टिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदा पराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्तान्तपोहोम जपादीन्यस्य दर्शनं महागुरुश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् इदं स्तोत्रं पितरः पुण्यं यः पठेत् प्रियतो नरः प्रत्यहं प्रातरुत्थाय पितृसरादिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञत्वादिवाञ्छितं नानापकर्म कृत्वापि यः स्तोति पितरं सुतः स ध्रुवं प्राविधायैव प्रायश्चित्तं सुखी भवेत् पितृप्रीतिकरैर्नित्यं
सर्वकर्माण्यथार्हिति। नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्टिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदा पराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्तान् तपोहोम जपादीन्यस्य दर्शनं महागुरुश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् इदं स्तोत्रं पितरः पुण्यं यः पठेत् प्रियतो नरः प्रत्यहं प्रातरुत्थाय पितृसरादिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञत्वादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्राविधायैव प्रायश्चित्तं सुखी भवेत्। पितृप्रीतिकरैर्नित्यं सर्वकर्माण्यथार्हिति। नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्टिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदा पराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्तान् तपोहोम जपादीन्यस्य दर्शनं महागुरुश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् इदं स्तोत्रं पितरः पुण्यं यः पठेत् प्रियतो नरः प्रत्यहं प्रातरुत्थाय पितृसरादिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञत्वादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्राविधायैव प्रायश्चित्तं सुखी भवेत्। पितृप्रीतिकरैर्नित्यं सर्वकर्माण्यथार्हिति। नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्टिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदा पराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्तान् तपोहोम जपादीन्यस्य दर्शनं महागुरुश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् इदं स्तोत्रं पितरः पुण्यं यः पठेत् प्रियतो नरः प्रत्यहं प्रातरुत्थाय पितृसरादिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञत्वादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्राविधायैव प्रायश्चित्तं सुखी भवेत्। पितृप्रीतिकरैर्नित्यं सर्वकर्माण्यथार्हिति। नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्टिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदा पराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्तान् तपोहोम जपादीन्यस्य दर्शनं
महागुरुश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम्। इदं स्तोत्रं पितरः पुण्यं यः पठेत् प्रियतो नरः। प्रत्यहं प्रातरुत्थाय पितृसरादिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञत्वादिवाञ्छितम्। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्राविधायैव प्रायश्चित्तं सुखी भवेत्। पितृप्रीतिकरैर्नित्यं सर्वकर्माण्यथार्हिति। इति श्री ब्रह्मकृतं पितृस्तोत्रं सम्पूर्णम्। ओम श्री पितृभ्यो नमः।